पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। नमस्ते। वयं गतवर्गे सङ्ग्राह्यविषयाः सरस्वती स्तोत्रद्वयं वयं दृष्टवन्तः। अद्य अग्रिमभागः अस्ति संस्कृतवाङ्मयपरिचयः। वाङ्मय इत्युक्ते अहं पूर्वम् उक्तवान् लिटरेचर्। एतस्मिन् पुस्तके महाभारतस्य परिचयः अस्ति। महाभारतस्य विषये महाभारतम् इतिहासः एकः इतिहासः इतिहासद्वयमस्ति। महाभारतम् अनन्तरं रामायणं द्वयमपि इतिहासः। पदम् इतिहासः इति ह आस इतिहास इति इत्युक्ते इतिवृत्तं ह इत्युक्ते निश्चयेन इण्डीड् अत्ते आस पुनः आसीत् अतः हिस्टरि एतद् काल्पनिककथा न वास्तविकघटनानाम् एकः सङ्ग्रहणम् अतः महत्त्वपूर्णविषयः। इतिहासद्वयं वयं ज्ञातवन्तः रामायणम् अनन्तरं महाभारतं। महाभारतस्य वैशिष्ट्यं बहु बृहत् अस्ति। महत्वात् महा भारतसंस्कृतिः युक्त एकघटनानाम् एकलेखनम् इतिवृत्तम् इति कारणात् महाभारतं। भारतं पदं कुतः आगच्छति? भरततः। भरतः दुष्यन्त् शकुन्तलायाः पुत्रः भरतः भागीरथीम् आनीतवान् सर्वं वयं जानीमः। तस्य देशः इति कारणात् भारतं महाभारतम्। अत्र ईदृश बृहत् काव्यम् अथवा इतिहासः अन्यत्र कुत्रापि नास्ति। ग्रीक् काव्ये इलियाड् अनन्तरम् अन्य एकः अपि अस्ति उलिसिस् इति चिन्तयामि। होमर् लिखितवान्। द्वयमपि योजयति चेदपि 10% भवति महाभारतस्य अपेक्षया। अनन्तरं रामायणस्य अपेक्षया अपि चतुर्गुण रामायणे सन्ति। महाभारतं बृहत् काव्यं। तत्र वैशिष्ट्यं महाभारतस्य लेखनम् अत्र दक्षिणभारते अभवत्। कर्णाटका मृतेश्वर इति एकं नगरमस्ति। अरेबियन् सागरः अस्ति किल तस्य पार्श्वे मृतेश्वर बृहत् मन्दिरं मुक्तेश्वरमन्दिरं बहु उन्नतगोपुरं 23 अट्टाः। तत्र बृहत् शिवलिङ्गमपि तत्र अस्ति। तत्र वैशिष्ट्यं किम् इत्युक्ते व्यासः महाभारतं रचयितुम् इष्टवान्, किन्तु यदा सः श्लोक उच्चारणं करोति कः लिखति कस्य सामर्थ्यमस्ति बृहत् इतिहासं सः रचयति। लेखकः कः? गणेशं प्रार्थितवान्, भवान् लिखतु, अहं वदामि, भवान् लिखतु इति।
सर्वं मृदेश्वरक्षेत्रे अभवत्, कर्नाटक, उत्तरकर्नाटक। गणेशः एकम् उक्तवान्, अहं लिखामि किन्तु एक कण्डीशन् अस्ति, भवान् मध्ये किमपि स्थगितं विपितं न करणीयं, प्रवाहरीत्या श्लोकाः आगच्छेयुः, तदा भवतः यत्र कुत्रापि स्थगितं भवति चेत् अनन्तरम् अहं न लिखामि इति गणेशः उक्तवान्। व्यासः अपि सामान्यः न। व्यासः किम् उक्तवान्, अस्तु भवान् लेखनात् पूर्वम् अर्थम् अवगम्य तदनन्तरं लिखतु करणीयम्। अस्तु, सः अपि अङ्गीकृतवान्। अतः उच्चारणं करोति, सः लिखति, मध्ये मध्ये किञ्चित् यदा चिन्तनं करणीयम् इति स्थितिः भवति चेत् तत्र व्यासः किं कृतवान्, व्यासरहस्यम् इति 800 श्लोकाः सन्ति, बहु कठिनश्लोकाः, अर्थ अवगमनं सामान्यविषयः न। अन्यथा सर्वम् अत्यन्तं सरलभाषया सः उच्चारणं कृतवान्, उक्तवान्, किन्तु कुत्रचित् 800 श्लोकाः, तद् व्यासरहस्यम् इति वदामः। किमर्थम् इत्युक्ते यदा तत् श्लोकं वदति गणेशः किञ्चित् समयं स्वीकरोति, एतस्य श्लोकस्य अर्थः कः इति, तत्क्षणे एषः अन्यविषयं चिन्तयित्वा अग्रे श्लोकान् वदति इति वदति। तादृशः एकः विषयः। अनन्तरं एतस्य अन्ये एकः अस्ति, पञ्चमो वेदः। पञ्चमो वेदः इति अपि प्रसिद्धः महाभारतं। महाभारते यदि हास्ति तदन्यत्र, यन्नेहास्ति न तत् क्वचित्। अत्र सन्धिविच्छेदं करोमि चेत् यत् इह अस्ति तद् अन्यत्र, यत् अत्र अस्ति तत् सर्वम् अन्यत्र अपि अस्ति। अन्यत्र यत् इह नास्ति, अत्र महाभारते यत् नास्ति न तत् क्वचित् कुत्रचित् नास्ति। अतः परिपूर्णविषयाणाम् अत्र एक लेखनं, विषयचिन्तनम् इति एतस्य अर्थः। महाभारते 18 पर्वाणि सन्ति, लक्षश्लोकाः 18। 18 प्रियविषयः, भगवद्गीतामध्ये 18 अध्यायाः, 18 भवति। आदिपर्वः, आरम्भे प्रथम आदिपर्वः, तत्र जनमेजय इत्युक्ते परीक्षित् महाराजस्य पुत्रः, अर्जुनस्य प्रपौत्रः। जनमेजय एकं यागं करोति, सर्पयागं करोति, सर्वसर्पान् मारयामि इति। अतः यागसमये अत्र वैशम्पायनः महाभारतं वदति। प्रथमं वैशम्पायनः एव अत्र जनमेजयस्य यागे महाभारतं वदति। तद् सर्वम् आदिपर्वे अस्ति। अनन्तरं गणेशः लिखति, सर्वम् आदिपर्वे अस्ति। अनन्तरं सभापर्व। सभापर्व हस्तिनापुरे माया एक सभा, अति उत्तमसभा निर्माणं करोति। अनन्तरं तत्र एव द्यूतक्रीडा भवति। अनन्तरं द्रौपद्याः वस्त्रावहरणं भवति। एतत् सर्वं सभापर्वे भवति। तदनन्तरं किं भवति वयं जानीमः, वनपर्व। 12 वर्षाणि वने पाण्डवानां वनवासः इति, वनं गच्छन्ति, वने वासः भवति, तस्मिन् विषये अस्ति वनपर्व। तदनन्तरं विराटपर्व, अत्र अज्ञातवासः 1 वर्षं विराटमहाराजस्य अत्र राज्ये एतद् भवति, अज्ञातवासः विराटपर्व। तदनन्तरम् उद्योगपर्व, परं युद्धं भविष्यति, युद्धनिमित्तं सर्वं सामग्री, अनन्तरं सर्वं प्रिपरेशन् इति वदामः किल, तत् सर्वं चलति। अनन्तरं मध्ये एतत् समरसशान्तिनिमित्तमपि प्रयत्नः चलति, किन्तु शान्तिः किमपि न भवति, युद्धमेव भवति इति स्थितिः। तत् सर्वम् उद्योगपर्वमध्ये अस्ति। अनन्तरं भीष्मपर्व, युद्धस्य आरम्भः। भीष्मसेनापतिः, कौरवसेनायाः सेनापतिः।
तत्र एव एतद् अस्माकं भगवद्गीतायाः बोधनं भीष्मपर्वे भवति। भीष्मपर्व तदनन्तरं भीष्मात् परं द्रोणाचार्यः सेनापतिः भवति, द्रोणपर्व। द्रोणाचार्यात् परं कर्णः भवति, अतः कर्णपर्वः। पर्वन् नपुंसकलिङ्गं कर्णपर्व। अनन्तरं शल्यपर्व, तदेव अन्तिमदिनं शल्यसेनापतिः भवति। अनन्तरं युद्धं तु समाप्तं भवति। अनन्तरम् एकं सौप्तिकपर्व, शल्यपर्व अनन्तरं शल्यपर्वमध्ये कुरुक्षेत्रयुद्धस्य समाप्तिः भवति, शल्यसेनापतिः। अनन्तरं सौप्तिकपर्व, सुप्, तदा सौप्तिक। इन्द्रासमये एषः अश्वत्थामा, अनन्तरं कृपाचार्यः, अन्ये एकः अत्र ये निद्रां कुर्वन्ति पाण्डवसैनिकाः, तान् सर्वान् मारयति। केवलम् अवशिष्टाः 7 सैनिकाः एव अत्र पाण्डवसेनामध्ये, 7 योद्धारः एव, अन्ये सर्वे मृताः अथवा मारिताः। अनन्तरं कौरवमध्ये 3 एव, ईदृशस्थितिः। अनन्तरं स्त्रीपर्व, तत्र गान्धारी, अनन्तरं कौरवाणां स्त्रीजनाः, पाण्डवानां स्त्रीजनाः बहु कोपं प्रकटयन्ति, दुःखं प्रकटयन्ति, युद्धकारणेन सर्वे मृताः इति दूषणं कुर्वन्ति। तदा गान्धारी कोपेन कृष्णं प्रति एकं शापं ददाति। एतस्य कारणं कृष्णः एव युद्धस्य, अतः कृष्णस्य उपरि शापं ददाति। एतत् सर्वं स्त्रीपर्वे अस्ति। तदनन्तरं शान्तिपर्व, तत्र युधिष्ठिरः तस्य पट्टाभिषेकं भवति, सः राज्यपालनं। शान्तिपर्व बहु बृहत् पर्व, तत्र कथं राज्यपालनं करणीयं सर्वं भवति। अनन्तरं भीष्मः जीवति, भीष्मः सर्वं बोधयति कथं करणीयं, तस्य मार्गदर्शनं स्वीकृत्य अत्र कार्यं चलति। शान्तिपर्वानन्तरम् अनुशासनपर्व, तत्रापि भीष्मस्य अनुशासनं, कथं राज्यपालनं करणीयम्, अनुशासनं, तस्मिन् विषये अत्र अनुशासनपर्व अस्ति। अनन्तरम् अश्वमेधयागं करोति युधिष्ठिरः, अर्जुनः सर्वत्र गत्वा जयं प्राप्नोति, सर्वम् अश्वमेधिकपर्व। अनन्तरम् आश्रमवासिकपर्व, तदा किं भवति, एषः धृतराष्ट्रः, सञ्जयः, अनन्तरं गान्धारी, अनन्तरं कुन्ती, ते सर्वे वनं गच्छन्ति। इतः परं वनाश्रमं भवतु इति। तत्र वने अग्निः भवति, अग्निकारणात् धृतराष्ट्रः, अनन्तरं गान्धारी, अनन्तरं कुन्ती सर्वे मरणं प्राप्नुवन्ति। किन्तु धृतराष्ट्रः पूर्वमेव सञ्जयम् उक्तवान्, भवान् अत्र न तिष्ठतु, भवान् हिमालयं गच्छतु इति। सः हिमालयं गतवान्, सः सुरक्षितः आसीत्, अन्ये ते मृताः। तत्सर्वम् आश्रमवासिकपर्व। तदनन्तरं मौसलपर्व, मौसल इत्युक्ते मेस्, मौसल संस्कृते मौसल। गान्धार्याः एकः शापः अस्ति किल कृष्णस्य उपरि, तस्य इदानीं प्रवृत्तिः। यादवजनाः परस्परं युद्धं कुर्वन्ति, परस्परं मारयन्ति, पूर्ववंशः यादववंशः नष्टः भवति, मौसलपर्व। तदनन्तरं महाप्रस्थानिकपर्व, तत्र युधिष्ठिरः, अनन्तरं पञ्चपाण्डवाः, द्रौपदी सर्वे देश अटनं कुर्वन्ति। तदनन्तरम् अत्र हिमालयं गच्छन्ति, हिमालये युधिष्ठिरं विहाय अन्य सर्वे पतन्ति। तद् सर्वं महाप्रस्थानिकपर्व। तदनन्तरं स्वर्ग आरोहणपर्व, अन्तिमपर्व, 18 पर्व। तत्र युधिष्ठिरकारणात् सर्वान् पाण्डवान् सर्वान् उत्थापयति, अनन्तरं ते स्वर्गलोकं गच्छन्ति इति स्वर्ग आरोहणपर्व इति समाप्तिः भवति। अत्र
एकः विषयः पश्यतु, गान्धारी शापं भवत्, अस्माकं कौरवाः अपि मरणं प्राप्तवन्तः, पाण्डवाः अपि मरणं प्राप्तवन्तः इति सा विचिन्त्य अनन्तरं सा शापं वै दत्तवती। शापकारणात् यत् यादवकुलनाशः अपि अभवत्। अन्तिमघट्टे कृष्णः वैकुण्ठं गन्तुम् इदानीं सिद्धः। तदा अत्र ये सन्ति तेषां कृते वदति, भवन्तः पृच्छन्तु, वरं ददामि इति। सर्वे पृष्टवन्तः, यत् प्रार्थितवन्तः तत्सर्वं कृष्णः दत्तवान्। तस्य एकः मित्रमस्ति उद्धवः। उद्धवः किमपि न पृष्टवान्। अतः एषः उक्तवान्, अरे भवान् पृच्छतु, किमर्थं तूष्णीं मौनम् उपविशति इति कृष्णः उद्धवम् उक्तवान्। उद्धवः अस्तु, एकं विषयं वदतु, कुरुक्षेत्रयुद्धस्य कारणं किं, केन कारणेन युद्धः जातः इति प्रश्नं पृच्छति। दुर्योधनः वा मूलकारणम्, अन्ये किमपि कारणमस्ति वा इति पृच्छति। तदा अनन्तरं सः वदति, यद्यपि दुर्योधनः दुष्टः भवतु, किमपि भवतु, भवान् तु देवः, भवान् एतत् स्थगितं कर्तुं शक्तवान् एव। भवान् किमर्थम् एतत् न भवतु इति सङ्कल्पं न स्वीकृतवान्, अनुमतिं किमर्थं दत्तवान् इति अपि एकः प्रश्नं पृच्छति। तदा कृष्णः वदति, एतत् भवितव्यमिति अस्ति विधि, तद् अहं परिवर्तनं कर्तुं न शक्नोमि, तद् पूर्वम् अहं वक्तुं न शक्नोमि, विधिः आसीत्। द्वितीयविषयः, भवान् पृष्टवान् केन कारणेन एतत्, सः उक्तवान् युधिष्ठिरः एव कारणमिति। कृष्णः आश्चर्यं जातम्, अरे किं वदति, युधिष्ठिरः सज्जनः उत्तमः, तेन कारणेन कुरुक्षेत्रयुद्धं वा? कृष्णः वदति, आम्, निरूपयतु। सः वदति, राजानां मध्ये द्यूतक्रीडा आसीत् तस्मिन् काले। दुर्योधनः अपि द्यूतक्रीडायां बहु तस्य आसक्तिः आसीत्। अनन्तरं युधिष्ठिरस्य अपि आसक्तिः आसीत्। किन्तु दुर्योधनः बहु बुद्धिमान्, सः तस्य सीमा ज्ञातवान्, तस्य सामर्थ्यं कियत्पर्यन्तं द्यूतक्रीडायाम् अस्ति इति सः ज्ञातवान्। अतः सः किं कृतवान्, जयप्राप्त्यर्थं शकुनीम् आनीतवान्। तदपि अनुमतिः आसीत्, प्राक्सि कर्तुं शक्नोति। अतः दुर्योधनः शकुनीम् आनीतवान्। अनन्तरं तस्य मनसि एक भ्रान्तिः अस्ति, अहं तु बहु अत्र मम सामर्थ्यमस्ति, अहं जयं प्राप्नोमि, तत् संशयः एव न आसीत् तस्य, किञ्चित् अहङ्कारः। अनन्तरं स्वस्य विषये बहु अधिकं मम यावत् सामर्थ्यमस्ति इति सीमा न अवगतवान्। अतः सः किं कृतवान्, स्वयं क्रीडितवान्। अनन्तरं नष्टं जातं, जयः दुर्योधनस्य पक्षे जयः अभवत्। तेन किं करणीयम् आसीत्, यदा दुर्योधनः अत्र शकुनीम् आनीतवान्, युधिष्ठिरः मम पक्षे कृष्णः क्रीडति इति वदति चेत् एतत् सर्वं विपरीतं भवति, युद्धमेव न भवति इति कृष्णः उक्तवान्। अस्तु, यावत्पर्यन्तं महाभारतस्य पूर्णकथाकथनं तु न साध्यम् अल्पसमये, किन्तु अस्माकं किञ्चित् परिचयः भवतु, तेन कारणेन वयम् एकैकपर्वे किम् अस्ति इति वयं पर्वणि किम् अस्ति इति वयं पश्यामः, पठितुम् इच्छा भवतु। अस्तु, इतः परं वयम् अग्रे गच्छामः। गतवर्गे वयं द्वितीयविभक्तिमध्ये किञ्चित् अभ्यासं कृतवन्तः। अत्र नामपदानाम् एतत् रूपाणि कथं पुल्लिङ्गे भवतु, स्त्रीलिङ्गे भवतु, नपुंसकलिङ्गे भवतु, एकवचने भवतु, बहुवचने भवतु, द्वितीयविभक्तिमध्ये कीदृशरूपाणि भवन्ति इति वयं बहु अधिकं दृष्टवन्तः। इदानीम् अत्र सर्वनामपदानां विषये किञ्चित् वयं दृष्ट्वा अग्रे गच्छामः। सर्वनामपदं केन कारणेन सर्वनाम,
सर्वनाम्नि युज्यते इति सर्वनाम. इदानीम् एकः गोविन्दः तिष्ठति, सः तिष्ठति, अनन्तरं मधुसूदनः तिष्ठति, सः तिष्ठति, बालकः तिष्ठति, सः तिष्ठति, अनन्तरम् अन्य कोऽपि गोपालकृष्णः तिष्ठति, सः तिष्ठति, शिवरामः तिष्ठति, सः तिष्ठति, सर्वत्र सः युज्यते सर्वनामपदं. तादृशमेव अत्र महिला पूर्णिमा तिष्ठति, पूर्णिमा पठति, सा पठति, अनन्तरम् अन्नपूर्णी पठति, अनन्तरं वसन्ता पठति, सा पठति इति. श्रुति पठति, सा पठति इति. सा सर्वत्र नामपदेषु पार्वती भवतु, पद्मिनी भवतु, सर्वत्र सा. अतः एतत् सर्वनामपदं. पुनः तत् फलं, तत् मन्दिरं, तत् गोपुरं, तदपि सर्वत्र गोपुरं भिन्नं, मन्दिरं भिन्नं, तदापि तत् इति सर्वनामपदं. अनन्तरम् अन्येक सर्वनामपदमपि अस्ति, भवान्. भवान् कः, भवान् कः? एके पञ्चपुरुषाः सन्ति, वयं पृच्छामः भवान् कः, भवान् कः, भवान् कः. भिन्नमनुष्याः, भिन्नपुरुषाः, किन्तु भवान् समानमेव भवान्. अतः भवान् अपि एक पदं, सर्वनामपदम्. अनन्तरं महिला भवति चेत् भवति, भवति. अस्तु. दूरे अस्ति चेत् सः, सः बालकः. इदानीं तं बालकम् आह्वयतु इति माता वदति. तं बालकम् आह्वयतु. इदानीं सः किम् अभवत्? तं बालकं माता आह्वयति. चिन्तयतु, माता आह्वयति. इदानीं माता कर्तृपदं प्रथमाविभक्तिमध्ये अस्ति, आह्वयति क्रियापदं वर्तमानकाले अस्ति, एकवचने अस्ति. इदानीं बालकम् आह्वयति, तं बालकम् आह्वयति. दूरे यः तिष्ठति, अतः सः प्रथमा विभक्ति एकवचनरूपम्. इदानीं द्वितीया विभक्ति एकवचने तं भवति, सः तं भवति. अनन्तरं सः गायति, ते गायकाः गायन्ति. सः गायकः गायति, ते गायकाः गायन्ति इति बहुवचने भवति. अत्र ते भवति, सः भवति चेत् तम् आह्वयतु, अथवा तान् आह्वयतु. बहुवचने तं तान् भवति, तान् गायकान् आह्वयतु, अथवा नमस्करोतु, तान् गायकान् नमस्करोतु इति. द्वितीयविभक्तिमध्ये बहुवचने तान् भवति, पुल्लिङ्गे तं तान्. सः ते, तं तान्. समीपे भवति चेत् एषः, एषः श्रीनिवासः लिखति. एतं श्रीनिवासम् अध्यापकः पृच्छति. श्रीनिवासं पृच्छति, समीपे अस्ति चेत् एतम्. अतः एषः द्वितीयविभक्ति एकवचने एतं भवति. एषः लिखति, एषः लिखति, एषः लिखति, एषः लिखति, एते लिखन्ति, एते बालकाः लिखन्ति. अतः एतं बालकं पृच्छति, एतान् बालकान् पृच्छति. कः पृच्छति? अध्यापकः पृच्छति अथवा माता पृच्छति. अध्यापकः एतं बालकं पृच्छति, अध्यापकः एतान् बालकान् पृच्छति. अतः अनन्तरं प्रश्नवाक्ये किं भवति? कम् आह्वयामि? अत्र पिता वदति एकं बालकम् आह्वयतु इति. तत्र बालकाः क्रीडन्ति, अत्र एकं बालकम् आह्वयतु इति वदति. पुत्रः न जानाति कं बालकम् आह्वयामि. कः कं भवति द्वितीयविभक्ति एकवचनं. कः एकवचनमेव, प्रथमाविभक्तिमध्ये अस्ति. इदानीं कम् आह्वयामि, कं पृच्छामि. अस्तु,
अनन्तरं कम् कः कौ कम् अनन्तरं कान् कान् पृच्छामि द्विवचनमनन्तरं पश्यामः बहु भ्रमणं भवति बहु रूपाणि भवन्ति अतः कं पृच्छामि कान् आह्वयामि केचन जनान् आह्वयतु इति वदति चेत् कान् आह्वयामि सर्वान् आह्वयामि वा अथवा केचन जनान् आह्वयामि कान् कम् कान् प्रश्नवाक्ये द्वितीयाविभक्ति एकवचने कम् भवति बहुवचने कान् इदानीं स्त्रीलिङ्गे सा युवती नृत्यति तां पश्यतु सा नृत्यति तां पश्यतु ताम् आह्वयतु इति किमपि तां सा तां भवति सः तं भवति सा तां भवति अनन्तरं सा युवती नृत्यति युवत्यः नृत्यन्ति दूरे ताः युवत्यः नृत्यन्ति इदानीं ताः युवत्यः नृत्यन्ति ताः युवत्यः आह्वयतु इदानीं ताः नृत्यन्ति बहुवचनं प्रथमाविभक्ति इदानीं बहुवचन द्वितीयाविभक्ति मध्येपि समानरूपं स्वीकरोति ताः सा एकवचने सा तां भवति अनन्तरं ताः एव भवति ताः महिलाः गायन्ति अहं ताः महिलाः आह्वयामि अथवा गुरुः ताः महिलाः आह्वयति ताः पदं समानं भवति यदा सीतापदं किं भवति सीता सीते सीताः प्रथमाविभक्ति द्वितीयाविभक्तिमध्ये सीतां सीते सीताः बहुवचने सीताः एव प्रथमाविभक्तिमध्येपि सीताः बहुवचने द्वितीयाविभक्तिमध्येपि सीताः बहुवचने समानं भवति तादृशमेव सर्वनामपदे अपि बहुवचने ताः समानं भवति ताः एव बहुवचने प्रथमाविभक्ति अनन्तरं ताः एव बहुवचन द्वितीयाविभक्तिमध्ये रूपम् अस्ति अनन्तरं प्रश्नवाक्यं का गायति बहुवचने काः गायन्ति काः भवति बहुवचने का गायति काः गायन्ति कः गायति पुरुषः गायति चेत् कः गायति पुरुषः भवति चेत् कः गायति अनन्तरं कं पृच्छामि कम् आह्वयामि कान् आह्वयामि अत्र सर्वं ताः भवति सा गायति ताः गायन्ति तां पृच्छामि एकवचने ताः पृच्छामि बहुवचने अनन्तरं का गायति काः गायन्ति प्रश्नसमये सर्वं स्त्रीलिङ्गे नपुंसकलिङ्गे किं भवति तत् फलं पतति अनन्तरं तत् फलम् आनयतु तत् फलं पतति भवान् तत् फलम् आनयतु इदानीं द्वितीयाविभक्तिमध्येपि तत् तथैव भवति नपुंसकलिङ्गे तु परिवर्तनं न भवति प्रथमाविभक्ति द्वितीयाविभक्ति समानरूपं स्वीकरोति इति पूर्वमेव वयं दृष्टवन्तः तत् अनन्तरं समीपे भवति चेत् एतत् पुष्पं सुन्दरमस्ति एतत् पुष्पं स्वीकरोतु अत्र एतत् पुष्पं स्वीकरोतु द्वितीयाविभक्तिमध्ये भवति एतत् पुष्पं सुन्दरम् अस्ति तद् प्रथमाविभक्तिमध्ये भवति प्रथमाविभक्ति भवतु द्वितीयाविभक्ति भवतु नपुंसकलिङ्गे समानरूपं स्वीकरोति
तादृशमेव तत् तानि तानि फलानि पतन्ति तानि फलानि आनयतु प्रथमवाक्ये तानि फलानि पतन्ति तत्र प्रथमाविभक्ति तानि इदानीं द्वितीयाविभक्तिरूपं कदा द्वितीयवाक्ये द्वितीयाविभक्तिरूपं भवति तानि फलानि आनयतु इदानीं भवान् तानि फलानि आनयतु तानि फलानि इति कर्म भवति इति कारणात् द्वितीयाविभक्ति अतः तानि प्रथमाविभक्तिमध्येपि तानि द्वितीयाविभक्तिमध्येपि तानि समानरूपं स्वीकृतं अनन्तरं किं पतति प्रश्नवाक्यं किं पतति फलं पतति कानि पतन्ति फलानि पतन्ति किं कानि अनन्तरं पुनः किं स्वीकरोमि द्वितीयाविभक्तिमध्ये किं स्वीकरोमि तत् फलं स्वीकरोतु किं स्वीकरोमि अथवा किं फलं स्वीकरोमि अहम् अत्र कर्म द्वितीयाविभक्तिमध्ये अपि किम् एव कानि फलानि अहं स्वीकरोमि फलानि सन्ति तानि फलानि सन्ति अहं कानि फलानि स्वीकरोमि अत्र पुनः द्वितीयाविभक्तिमध्ये अपि कानि भवति किं कानि प्रथमाविभक्ति अनन्तरं द्वितीयाविभक्तिमध्ये अपि किं कानि अनन्तरं भवान् पठति भवन्तम् अहं नमामि द्वितीयाविभक्ति भवान् भवन्तं भवति भवन्तम् अहं नमामि भवान् भवन्तौ भवन्तः भवन्तः पठन्ति इदानीं किं भवतः भवान् भवन्तौ भवन्तः भवन्तं भवन्तौ भवतः भवतः इति रूपं द्वितीयाविभक्ति बहुवचने भवति भवतः अहं नमामि भवन्तम् अहं नमामि भवतः अहं नमामि इति भवान् शब्दस्य रूपम् एकवचने द्वितीयाविभक्तिमध्ये भवन्तं भवति अनन्तरं द्वितीयाविभक्ति बहुवचने भवतः भवति अनन्तरं भवती भवति चेत् भवती लिखति भवत्यः लिखन्ति भवती लिखति भवतीम् अहं नमामि भवती लिखति अहं भवतीं नमामि अत्र अहं भवतीः नमामि महिलाः सन्ति पञ्चमहिलाः सन्ति चिन्तयतु लिखन्ति अतः भवती लिखति भवती लिखति भवती लिखति अथवा भवती भवती भवत्यः लिखन्ति अहं भवतीः तत्र भवतीः नमामि भवती लिखति अत्र भवतीं भवतीः इति भवति एतत् पर्याप्तं वयम् इतः परम् अग्रे गच्छामः